ॐ वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। धन्यवादाः महोदय। तु वयं कुत्र स्थगितवन्तः स्थगितवत्यः तत्र 12 पुटे स्थगितवत्यः खलु वयं तत्र विवरणं अन्तिमविवरणं महोदय पर्यन्तमेव पठितवन्तः। कर्तरिप्रयोगे तत्र सकर्मकं द्विकर्मक अकर्मकम् इति पठितवन्तः। तदनन्तरं कर्तरिप्रयोगे तत्र के विभक्तयः भवन्ति इति पठितवन्तः खलु। तत्र प्रथमा विभक्त्यां कर्ता भवति, द्वितीया विभक्त्यां कर्मपदं, तदनन्तरं कर्ता अनुसृत्य एव क्रियापदं भवति। तदेव पठितवन्तः। तत्र किमपि क्लेशः अस्ति वा, किमपि सन्देहः अस्ति वा? तत्र न अग्रे गच्छामः वा? तत्र अभ्यासं कृत्वा तदनन्तरम् आत्मनेपदी इत्यस्मिन् पाठे आरम्भं कुर्मः। तो इदानीं वयं त्रयः एव स्मः खलु। त्रयः न, कथं भवति? त्रयः इति पुल्लिङ्गे अस्ति, पुंसि। तु स्त्रीलिङ्गे तिस्रः। इदानीं वयं तिस्रः एव स्मः। तु आरम्भं कुर्मः। एकमेकं पठित्वा गच्छामः। प्रथमं तु रीता महोदय, भवती तु तत्र 15 सन्ति खलु। 15 अभ्यास षष्ठे अभ्यासे 15 सन्ति। तु पञ्च कुर्मः वा? पृष्ठसङ्ख्या महोदय 12 अथवा एकमेकं कृत्वा गच्छामः, चिन्ता मास्तु। रीता महोदय, भवती प्रथमं करोतु। प्रथमं निर्देशकं पठित्वा अग्रे पठतु। अधस्तनवाक्येषु सकर्मकवाक्यं किम् अकर्मकवाक्यं किम्? न पूर्वस्मिन् पुटे षष्ठे अभ्यासे अधो निर्दिष्टेषु क्रियापदेषु कानि सकर्मकाणि कानि अकर्मकाणि इति आवरणे निर्दिशत। उदाहरणं पठतीति सकर्मकः। सो लिखति सकर्मकः। सकर्मकः धातुः। सम्यक् एव, सकर्मकः धातुः। रमा महोदय, म्यूट् मध्ये अस्ति वयं तिस्रः एव स्मः खलु। तु म्यूट् करणीयमिति नास्ति, भवती अन्म्यूट् मध्ये एव तिष्ठतु। धातु अकर्मकः धातु। सम्यक्। शृणोति इति भवती एव पठतु महोदय। श्रु धातु सकर्मकः अस्ति। सम्यक्। किं शृणोति इति भवति खलु, गीतं सम्यक्। अग्रिमं पश्यति दृश् धातु सकर्मक धातु। उत्तमम्। अग्रे उपविशति स्था धातु अकर्मकः अस्ति। कथं वदामः? उपसर्गपूर्वक स्था धातुः इति। तत्तु सम्यक् एव, भवती सम्यक् उक्तवती। तत्र किमर्थम् उपसर्गं प्रति ध्यानं भवेत् इत्युक्ते केषुचन स्थानेषु यदि किमपि एकम् उपसर्गः भवति चेत् तत्र भेदः भवति। With some upasagas, it becomes even an akarmaka dhatu will become sakarmaka. So we have to keep that in mind. So vadatu mhoday. So
उपविशति उपसर्गः सा धातु अकर्मके अस्ति। सम्यक् अकर्मक उत्तिष्ठति तदपि सा धातु एव। पुनः वदतु उत् उपसर्गपूर्वकः स्था धातुः इति वदतु। उत् उपसर्गपूर्वकः स्था धातुः अकर्मकधातुः। सम्यक् सम्यक्। नमस्ते कञ्चन महोदय। ओ सा श्रोतुं न शक्तवती इदानीं। आगच्छति। श्रूयते वा महोदय? कञ्चन महोदय नमस्ते। नमस्ते महोदय, कथमस्ति भवती? सम्यक् अस्मि महोदय। इदानीं 12 पुटे स्मः, सम्भाषणसोपाने एव। तत्र अभ्यास षष्ठे अभ्यासे स्मः। तत्र रीता महोदय, रमा महोदय, तदनन्तरं भवती पठतु। इदानीं सप्तमे स्मः। वदतु। आह्वयति ह्वे धातु आ उपसर्ग पूर्वकः। उपसर्गपूर्वकः उपसर्गपूर्वकः ह्वे धातु सकर्मक। तत्र हू धातु वा ह्वे धातु वा? अहं विस्मरामि। हू धातु इति चिन्तयामि। एकनिमिषं पश्यामः। ह्वे हू इति नास्ति वा? न ह्वे वा? ह्वे धातु। न ह्वे न हू धातु एव। ह्वे इति अन्यत् अस्ति। न ह्वे एव। ह्वे एव। ह्वे किमर्थं तत्र टु वै वित् चैलेंज टु कॉल इति अपि अस्ति। सम्यक्, क्षम्यताम्। ह्वे एव, ह्वे धातु। पुनः वदतु महोदय। उपसर्गः पूर्वकः ह्वे धातु आह्वयति इति भवति सकर्मक। आम्, काम् आह्वयति इति ताम् आह्वयामि इति वक्तुं शक्नुमः। तत्र समस्तपदं भवति। आङ् उपसर्गपूर्वकः ह्वे धातुः इति। उपसर्गः पूर्वकः इति अत्र पूर्वकः इति अहं चिन्तयामि समस्ते एव भवति इति। अहम् एकवारं पश्यामि यदि तत्र भिन्नं भिन्नं कृत्वा भित्त्वा वक्तुं शक्नुमः वा। परन्तु इदानीम् अस्माकं कृते समस्तपदे वदामः, समस्तपदम् उपयुक्त एव वदामः। तु आङ् उपसर्गपूर्वकः ह्वे धातुः तत्र अकर्मकः। सम्यक्। जानाति ज्ञा धातुः सकर्मकधातुः। सकर्मकधातुः। सम्यक्। आम्, कञ्चन महोदय। क्रीणाति अपि सकर्मक। आम्, क्री धातुः सकर्मकः। सम्यक्। अग्रिमम्। विकसति। कस् इति चिन्तयामि। वि उपसर्गः अस्ति। कस् धातु। कस् इत्युक्ते तत्र कस् गतौ इति अस्ति। तु गच्छति इति तत्र कुल् जाता है खलु। तो तस्मात् एव तु बहवः सन्ति गतौ इति। तु अत्रापि कस् तु वि उपसर्गपूर्वकः कस् धातुः। पुनः वदतु महोदय। वि उपसर्गः पूर्वकः कस् धातु विकसति सकर्मकं भवितुम् अर्हति वा? किं विकसति? पुष्पं तु कर्ता अस्ति। टु ब्लूम्, टु ग्रो इति अस्ति। यदि टु ग्रो इति भवति चेत् तत्र कथं भवति? हौ डु यु ग्रो इति भवितुम् अर्हति। केन रूपेण विकसति अथवा तत्र कदा विकसति इति सर्वेषां भवितुम् अर्हति। परन्तु किं विकसति इति न भवितुम् अर्हति। तत्र किमर्थं तत्र भ्रमः भवति इत्युक्ते पुष्पम् इति नपुंसकलिङ्गे अस्ति। तत्तु प्रथमा विभक्ति एव, द्वितीया विभक्त्यां नास्ति। पुष्पं किं विकसति इति वक्तुं शक्नुमः वा? न, तत्तु न वक्तुं शक्नुमः। तत्र यदि णिच् प्रत्ययः योजयामः तत्तु भवितुम् अर्हति। वाट् कासेस् इट् टु ब्लूम् इति भवितुम् अर्हति। सूर्येण विकसति इति वक्तुं शक्नुमः।
परन्तु किं विकसति इति न भवितुमर्हति। विद्याविभक्त्यां ओहो। किमपि न भवति तत्र उत्तरं। तु हम्म, अकर्मकधातुः। सम्यक्। अस्ति आम्। कम्पते कम्प शिव कम्प आत्मनेपदी धातु कम्पते कम्पते अकर्मक सम्यक् अकर्मकधातुः। काञ्चन महोदय। श्लाघते श्लाघते इस् आत्मनेपदी श्लाघ सकर्मकः अस्ति। सकर्मकः। किमर्थम् इत्युक्ते तत्र अध्यापकः कं श्लाघते, छात्रं श्लाघते इति वक्तुं शक्नुमः। तत्र श्लाघ धातुः एव खलु। आं महोदय, श्लाघ प्रशंसायां तु सकर्मकः धातु। अग्रिमं टीचा महोदय। निरीक्षते नि उपसर्गः पूर्वकः निर् आम् महोदय निर् उपसर्गः पूर्वकः ईक्ष धातु आत्मनेपदी निरीक्षते। किं निरीक्षते? सकर्मकः अस्ति। सकर्मकः एव इति चिन्तयामि। तत्र निरीक्षते इत्युक्ते अर्थः कः? निरीक्षते to see or to inspect inspect इति निरीक्षते इति, not expectation. No expectation. निरीक्षकः means inspector. Inspection. सम्यक्. My vocabulary is woeful. That's where I learn so much from the class actually. Yes. Agre. Rama Mahodaya. पलायते पल् धातु इति पलायते। तत्र दशमे गणे अस्ति वा? तस्मात् एव पलायते इति भवति वा? पला कथं भवति? चोरयति पलायते इति किमर्थं नास्ति? अष्टाध्याय्यां नास्ति वा? अहं किमपि अशुद्धं लिखामि वा? भवन्तः पश्यन्तु। पलायते अस्ति वा? मह्यं किमर्थं न दृश्यते? पल् इति अस्ति। महोदय, is it the same? पल्वते पलायते अस्ति, परन्तु सर्च मध्ये न दृष्टं मया। पल् महोदय, I got it. ल हलन्त पलायते इति दृश्यते। ऋजन्ते पला न महोदय, it's different. ऋजन्ते it is पालयति, so पलायते is not there. पलायते इति तत्र it is actually grayed out if you see pal dhatuhu. If you search, I'll share my screen. I don't know why it's grayed out. See this? पल is रक्षणे अपि। अत्र पश्यतु। पलं रक्षणे इति अस्ति चुरादिगणे, to protect, to govern. परन्तु कर्तरि प्रयोगे तत्र अर्थानुसारेण पलायति इति तत्र चोरः he protects himself. चोरः पलायते, स्वं पलायते इति भवति वा? न महोदय, पालयति इति अस्ति। अत्र पश्यतु। पालयते इति भवति। पालयते, नाट् पलायते। पालयति वा? पल् पालयति। तत्र अत्र किम् अस्ति? पलति इति अस्ति। ओहो, अत्र पलायते इति they won't have given a wrong thing. तत्र एकनिमिषम्। अहं पलायनम् is a word. पलायनम् इति धातु 360 मध्ये एकवारं पश्यामि। He still is fixing up, no? ashtadhyayi.com. So everywhere it is still being fixed up. So let's see what happens. Palayate. अत्रापि न दृष्टं। पलायते इति न दृष्टं। पलायनं भवति इति मया श्रुतम्। इति सम्यक् अस्ति महोदय। पलायनं भवति। पलायते कथम् आगच्छति? पलायते। But this is by a very well-known author. They wouldn't have made that many mistakes. I don't know. Very strange. एकनिमिषम्। अत्र पश्यामः। यदि कोशान्वेषणे गच्छामः चेत् किं भवति इति पश्यामः वा? कोशमध्ये महोदय अस्ति। अस्ति वा?
पलाय पलाय अस्ति verb is given that way. हाँ, Spoken Sanskrit मध्ये. स्पोकन् संस्कृत कोशान्विष मध्ये स्पोकन् हम्म। संस्कृत बहु सम्यक् नास्ति महोदय, तदेव क्लेशः। महोदय कोश कोशान्वेषः says palaya is the word कोशान्वेषः which one in the अष्टाध्यायी dhatu in this one in अष्टाध्यायी अष्टाध्यायी कोशान्वेषः अस्ति तत्र पलाय हलन्त पलाय इति something is there ओ इस् इट् to अ stay धातु, इस् इट् अ नाम धातु? एकवारं पश्यामः वा? अथ कथं भवति भाग् जाना पलाय? आप्ते मध्ये अस्ति चेत् तत्तु सम्यक् एव भवति। to escape to पलाय die इति away कथञ्चित् तत्तु कुत्र अस्ति पलाय? go down महोदय Oh, आपटे the संस्कृत prakriya is हिंदी not. डिक्शनरी अत्र महोदय सेकेंड कॉलम मध्ये पलाय इति अस्ति, परन्तु प्रक्रिया नास्ति। तु कथम् अभवत् इति न जानामि। तत्तु धातु धातु अत्र भवति वा पलायनम्? एकवारम् अत्र पश्यामः। पलायनम् इति कृदन्तरूपमाला अस्ति, तत्र पश्यामः। गतौ ऐ गतौ एतत् किम्? ओ इज इट अयगतौ आयकः, तस्मात् पल् प्लस आय् इति भवति वा? पल प्लस आय कथञ्चित् तत्तु अत्र उपसर्गः स्यात्। एतत्तु अस्माकं कृते सम्यक् नास्ति। मया न पठितुं शक्यते। तु अत्र किमपि अस्ति, अत्र साधारणधातुः नास्ति, अत्र पल् धातुः इति न भवितुम् अर्हति। तु कथञ्चित् तत्र किमपि अन्यत् प्रक्रिया अस्ति, अन्या प्रक्रिया अस्ति। पल् धातोः पलाय इति भूत्वा तस्मात् पलायते इति आत्मनेपदीरूपं भवति इत्येव अस्माकं कृते इदानीम् आवश्यकं। तु पलाय् इति धातुरूपः अस्ति। चोरः पलायते इति भवति चेत् तत्र भवितुम् अर्हति वा, कर्मपदं भवितुम् अर्हति वा इत्येव प्रश्नः इदानीं। चोरः पलायते, चोरः किं पलायते इति न भवति। टु फ्ली इति अस्ति खलु, टु रन् अवे इति अस्ति। सो the thief runs away. The thief what runs away doesn't make sense खलु? No, it doesn't make sense. To steal, if he's stealing or if he's protecting, then we can say there is a karma padam. What is he protecting? What is he stealing? Iti bhavitum arhati. But if the thief is running away, dhavanam, if he is running away, there is no karma padam. तो अर्थानुसारं अत्र अकर्मकः इत्येव चिन्तयामि, परन्तु दृष्ट्वा वदामि। यदि अग्रे यदि पुनः आगच्छति चेत् वयं द्रष्टुं शक्नुमः। अत्र अन्ते अस्ति वा आन्सर्स्? अस्ति खलु? सन्ति खलु? अत्र परिशोधनं परिशिष्टम् उत्तराणि सन्ति खलु? पश्यामः। एतत्तु तृतीयः पाठः वा? अकर्मक कुत्र दृष्टं महोदय? उत्तराणि अभ्यासः 6 पेज 96 मध्ये महोदय। 96 सेकेंड कॉलम षष्ठः ओ राइट, आम् सम्यक्। अकर्मकमेव वा? अकर्मकं सम्यक्। आम्, अग्रे मा पश्यन्तु। अन्यान् मा पश्यन्तु। सहते इदानीं का वदति महोदय? अहं चिन्तयामि सहते सकर्मकम्। सह धातु उभयपदी धातु अस्ति। It is to bear or to tolerate. What does he bear? What does he tolerate? इत्यत्र उत्तरं दुःखं सहते। सकर्मकः। रमा महोदय, भवती अग्रिमं वदतु। रीता महोदय। सारी, रीता महोदय, क्षम्यताम्। खिद्यते खिद् इति धातुः अस्ति। खिद् इति धातुः। खिद्यते आत्मनेपदी। हिंसायां वा? खिद्यते खिन्नं भवति।
अहमपि तदेव चिन्तयामि खिन्नं भवति तत्र इति। इत्युक्ते किं पीडितम् अस्ति खलु आम् आम् तत्र परन्तु तस्मात् एव भवति खलु किं पीडितं तस्मात् पीडितम् इति भवितुम् अर्हति कं पीडितम् इति भवितुम् अर्हति वा कं न पीडितं स्वयमेव खिद्यते एफेक्ट् इस् ऑन मी अहं अत्र पश्यन्तु खिन्नं शेर् स्क्रीन् करिष्यामि एकनिमिषम् अत्र गणभेदे यदि विपरीतगणः अस्ति चेत् तत्र सकर्मकः अथवा अत्र खिद् द्विवादिगणे मध्ये तत्र अकर्मकः इति टु बी सैड टु बी डिस्प्लीज्ड तत्र भावः अस्ति खलु तो खिन्न होना दुख होना इति दुख सहन करना इति तो तत्र कम अकर्मकः भवति अत्र किम् अत्र द्वितीयां तत्र तुदादिगणे दुख देना इति अस्ति तु कम अत्र पश्यामः खिदन्ति इति अस्ति खिन्दति इति अस्ति तु अत्र रूपम् अन्यत् रूपं भवति खलु खिद्यते इति एतदेव अकर्मकः टु बी डिस्ट्रेस्ड् इति भावार्थे अस्ति भावार्थे अस्ति टु बी डिस्ट्रेस्ड् इति अस्ति तस्मात् अर्थानुगुणं तत्र अकर्मकः एव अस्तु खिद् अकर्मक so there are three forms I didn't know very we have a long way to go it's okay रमा महोदय अग्रिमं भवती तत्र ओके अधस्तनवाक्येषु सकर्मकवाक्यं किम् अकर्मकवाक्यं च किम् इति आवरणे लिखत बालकः पतति अकर्मकधातु अकर्मकत्वमेव दर्शयति सम्यक् महोदय कञ्चन महोदय गीता शृणोति सकर्मक गीता किं शृणोति गीता शृणोति सकर्मकः छात्राः पृच्छन्ति किं पृच्छन्ति प्रश्नं पृच्छन्ति सम्यक् छात्राः सकर्मक सकर्मक तत्र सकर्मक इति भवति द्विकर्मकः अपि भवति पृच्छन्ति इति तत्र कं पृच्छन्ति अध्यापकं पृच्छन्ति किं पृच्छन्ति प्रश्नं पृच्छन्ति इति तत्र द्विकर्मक धातु अस्ति we will go and more in detail into Dvikarmaka when we do Prayoga Vistarah. Right now we'll just go with what the lessons is, finish the Sambhashana Sopanam, then we'll go to Prayoga Vistarah. Okay. Tamam. Lekani asti. Asdatu, so akarmaka dhatu. Samyak. सा जानाति सा जानाति अच्छा कंचन सॉरी वदतु न अहम् अनन्तरं वदामि that क्रम will उत्तरं न दत्तवती इदानीं भवती वदतु कञ्चन महोदय चिन्ता नास्ति स जानाति इट् इस् सकर्मकः सः कं जानाति पाठं विज्ञानं जानाति किं सम्यक् शुनकः दशति दशति बैटिंग किं कं दशति बालकं दशति सकर्मक यानानि तिष्ठन्ति सो स्था धातु सो अकर्मक धातु तत्र कं तिष्ठति कं तिष्ठन्ति किं तिष्ठन्ति इति न भवितुमर्हति अकर्मक कञ्चन महोदय अहम् इच्छामि सकर्मक अहं लड्डुकम् इच्छामि अहमपि महोदय नदी प्रवहति नदी प्रवहति प्र उपसर्ग पूर्वकः वह धातु प्रवहति अकर्मक तत्र अर्थानुगुणं द्विविधः भवितुम् अर्हति यतः यदि नदी प्रवहति इत्युक्ते तत्र टु कैरी इति भवति वहति इति इट् कैरीस् इन् द वाटर्स् इति द लोड् इट् कैरीस् द लोड् इति अस्ति खलु तत्र सकर्मकं यदि केवलम् इट् फ्लोस् इति अस्मिन् अर्थे अस्ति
then it is akarmakam. अकर्मक So it is अत्र both. अकर्मकः अस्ति अत्र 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 नदी प्रवहति इति तत्र किं प्रवहति इति न लिखितमस्ति, परन्तु we can say अर्थानुगुणं we can write for ourselves because it's our own textbook. तो अर्थानुगुणं तत्र द्वयमपि भवितुम् अर्हति इति लिखितुं शक्नुमः. लिखितं. So to flow द्विकर्म. इत्यस्मिन् अर्थे to flow it will be akarmaka. To carry will be sakarmaka. So in Ashtadhyayi, hopefully, 1 minute. Let us see. In Ashtadhyayi, it should be given. Oh no, in Ashtadhyayi, it doesn't have the pra upasarga. No. So it will only be vah dhatu. Vah dhatu, there it means nayati. So there, oh no, it will have vahati as in flow also. Let's see. Let's check our assumption. Both, no, Hypothesis Mahoday. should be correct or not. Let us see. Vah. Because vah Vah also dhatu. means to flow. Atra Dvikarmaka. द्विकर्मकः, परन्तु द्विकर्मः कुत्र कस्मिन् अर्थे इत्युक्ते टु Hmm. carry नयति इति अर्थे it is द्विकर्मक. To haul, to drag, to propel, तस्मात् it is द्विकर्मक. But to flow इत्यस्मिन् अर्थे it is अकर्मक. Ashtadhyayi will do that. Ashtadhyayi, even if one of the meanings is sakarmaka, it will write sakarmaka. That is why dhav dhatu is written as sakarmaka. But for us, the regular meaning for dhav dhatu is to run. And there it is akarmaka. But dhavati also means dharati. I think something. Some meaning is there. Where it? I'll show you. 1 minute. Might as well look at it. 1 minute. So dhav, because that is the clearest one to see when we see dhav. When you see dhav dhatu, it means to run. It also means to flow in vah ityasmin arthe. Parantu to cleanse and to wash. Swachh karna ityasmin arthe khalu. Gati shuddhayoho. So tatra arthadvayam asti pashyantu. Dhavam gati shuddhayoho. To gatyasmin arthe api asti. Shuddha kartu shuddham shuddhikarana karanaarthe api asti. तो शुद्धीकरणार्थे तत्र सकर्मकं. गच्छति इत्यस्मिन् अर्थे अकर्मकं तदेव. परन्तु एकस्मिन् अर्थे सकर्मकम् अस्ति, तस्मात् अष्टाध्याय्यां सकर्मक इति दर्शयति. परन्तु अस्माकं कृते तु अर्थानुसारं वयं ज्ञातुं ज्ञानम् आवश्यकम्. अग्रिमः कः? चोरः पलायते. पलायते. महोदय, रमा महोदय खलु? चोरः पलायते. सेम् पलायते अकर्मकधातु. अकर्मकधातु. अत्र पला इति दृष्ट्वा आगमिष्यामि. अहं सर्वदा अहं तदेव वदामि, दृष्ट्वा आगमिष्यामि इति, परन्तु न दृष्ट्वा आगन्तुं शक्यते. क्षम्यताम्. I will look for it. अहं महोदय स्मरामि. I will send a message. Please स्मारयतु. एकवारं स्मारयामि. धन्यवादः. आचार्य महोदय भवती वदतु. देवः रक्षति. सकर्मक. कं रक्षति? सम्यक्. विद्यार्थी प्रयतते. प्र उपसर्गः पूर्वकः यत इति धातु प्रयतते. विद्यार्थी प्रयतते. तो प्रयत्नं करोति इत्यस्मिन् अर्थे अस्ति. सो अकर्मकः अस्ति. तत्र प्रष्टुं शक्नुमः वा? किं प्रयतते इति वक्तुं शक्नुमः वा? कस्य प्रयत्नं करोति? पठनस्य प्रयत्नं करोति इति भवितुम् अर्हति खलु? तु पठनं प्रयतते. If you'll remember, I think it was it in Pravesha or was it in the next one? I don't remember. But you can convert from the Kriya Padam to Karoti to Shashti Vibhakti and Karanam, Lyut. You can add. So you can do the same thing. So Vidyarthi Prayatnam Karoti. Kasya Prayatnam Karoti. Pathanasya Prayatnam Karoti. Dhavanasya Prayatnam Karoti. Ityukte Tatra Dhavanam will be Dhavanam Prayatate. When you convert it back to the Kriya Padam. Does that make sense? So you can ask that question like that also. When you convert it to Prayatnam Karoti, when you add the Lyut,
when you make it prayatnam, when you make it into the noun form of the verb, then you can ask shashti vibhakti. If the shashti vibhakti has an answer, then the dvitiya vibhakti will have an answer in the original kriya padam. Okay. Does that Okay. make sense? Yes, yes, yes. That's So nice. some of these kriya padams are strange, no? We have not seen those. So to ask the question of the kriya padam is a little hard. But if we convert it into the lyut, then we can ask the kriya padam shashti vibhakti. If lyut is samyak sarthak, then it is sakarmaka. If lyut it comes with, we can say with shashti vibhakti, vibhakti-antam, then it is sakarmaka. Yes. We should test that actually. Chorah palayanam karoti. Kasya palayanam karoti iti na bhavitum arhati. None. So akarmaka. So this is sakarmaka. By Mohdai, kasya palayanam karoti means he's running from or Tasmat palayanam karoti iti bhavitum arhati. okay. Arakshakaat palayanam karoti iti bhavitum arhati. Parantu kasya iti na bhavitum arhati. Swasya eva tatra. Swasya eva palayanam. Parantu that, see, we are not at that level yet. Even I am not. I mean, not even. I am not at that level. Neither are. We are not all at that level. I don't want to try and think. Okay. So, sorry. I didn't mean to say it like that. Agre gachami. Shatraha spardhante. Spardh dhatu. That is sakarmaka dhatu. Kim spardhante, football, kridam spardhante. Pakshihi uddayate. Pakshi. Pakshi uddayate. D dhatu akarmakah asti. Akarmakah. So ut upasarga purvakah D dhatuh akarmakah. Akarmaka rupameva asti. Samyak. Aham manne. Aham manne. I have not asked such questions ever before. Aham manne. Aham chintayami. Iti bhavati. Chintayami. Aham chintayami. Aham bhavayami. Iti. Aham kim chintayami? Sakarmaka. Sakarmaka. Man dhatuh sakarmakah. Tatra manye iti tatra manute va? Katham bhavati? Man dhatu. Man dhatu rupani. Manyate, manyete. Manyate, manyete, manyante. Atrapi bahavaha ganaah santi. अतो दिवादिगणे तत्र मनुते अपि अस्ति. मन्यते इति दिवादिगणे अस्ति. मनुते इति तत्र तणादिगणे अस्ति. मनुते इति भवति तत्र. परन्तु द्वयमपि सकर्मकमेव. केवलं चुरादिगणे अकर्मकः अस्ति. तत्तु किमपि अन्यत् अस्ति. तत्र किमर्थं ग्रे अभवत् इति न जानामि. अविद्यमानः कौमुद्याम् अविद्यमानः अस्ति. तु कौमुदी सिद्धान्तकौमुद्यां नास्ति इत्यस्मात् तत्र ग्रेड् औट् अस्ति. दृश्यते खलु भवतः? If you click on that I, this thing, information. So atra it shows I. It is कौमुद्यां मान इत्यस्य अयं पाठभेदः सिद्धान्तकौमुद्यां न विद्यते. परन्तु माधवी यथा तु वृत्तौ in two other books निर्दिष्टः लभ्यते. तस्मात् एव अत्र दृश्यते. But it is grayed out in the original thing. That's why it doesn't come when you do the search. You won't find manayate when you search for manayate here. Or maybe you will. I don't know. We will fill. We found it more. We find it. We find it. That palayate got me confused. Okay. Yeah. All right. Okay. Avagatam khalu? So manye iti tatra manye sakarmaka. So very important to know the sakarmaka akarmaka, because when we go into prayoga vistaraha and we do dvikarmaka and all that, no, it is very important. And when we change the prayoga, karmani prayoga, bhave prayoga, all that, if it is akarmaka, we have to go necessarily into from akarmaka only it will happen bhave prayoga. Sakarmaka will be can be into karmani or bhave depending on how the sentence is structured. And we should know whether it is dvikarmaka or not. And that is the more than 3/4 of the book is dvikarmaka dhatus. Or half the book is dvikarmaka. So we'll go into it next after. Agre उदाहरण अनुगुणान्
अधस्तनवाक्यानां विश्लेषणं कुरुत. If you don't understand the exact padacheda of the instructions, also ask, okay? Okay. बालिका गीतानि वाक्यानि कर्तुः वचनं कर्मणः वचनं क्रियापदस्य वचनं पुरुषः च. ओके. बालिका गीतानि शृणोति. बालिका एकवचनं, गीतानि बहुवचनं, क्रियापदम् एकवचनं. प्रथमपुरुषः. सः फलानि आनयति. सः एकवचनं कर्तुः, फलानि बहुवचनं कर्म, आनयति एकवचनं प्रथमपुरुषः. कदा प्रथमपुरुषः न भवति कञ्चन महोदय? when prathama purusha, no. What will the karta be if it is uttama purusha or madhyama purusha? Karta will be bhavan or tvam. Not bhavan. Bhavan is still prathama purusha. Astu. No. Etaha, tani. That is all still prathama purusha. Tvam. Then it is yushmat shabda. Yushmat shabda is and asmat shabda. And asmat shabda is uttama purusha. You know it. You just couldn't say it. I know. Continue, Mahoday. Kanchan. Etaha lekhanihi krinati. Krinanti. Etaha is karta, bahuvachanam. Lekhani also karma, bahuvachanam. Krinanti bahuvachanam. It is prathama purusha. Samyak. तत्र कर्तुः वचनम् इत्युक्ते कर्तुः इति विभक्ति का? कर्तुः पंचमी षष्ठी. षष्ट्यन्ते अस्ति. कर्मणः अपि षष्ट्यन्ते एव अस्ति. कर्मन् शब्दस्य षष्ट्यन्ते तत्र कर्मणः इति भवति. तत्र क्रियापदस्य इति सर्वत्र तत्र षष्ट्यान्ते एव अस्ति. कर्ता इति शब्दस्य, कर्तृशब्दस्य कर्तुः वचनं बिलोङ्गिङ्ग् टु द कर्ता इति. अग्रिमं रीता महोदय. माता अन्नं परिवेशयति. माता एकवचने, अन्नं कर्मपदं द्वितीया विभक्ति वचनं किं? सम्यक्. वचनं परिवेशयति प्रथमपुरुषः एकवचनं. सम्यक्. विश् धातुः तत्र णिच् अस्ति. परिवेशयति इति णिच् अस्ति. सेवकः कार्याणि करोति. सेवकः एकवचनं, कार्याणि बहुवचनं, करोति कृ धातु प्रथमपुरुषः एकवचनं. सेवकः. उत्तमं. तत्र सर्वदा क्रियापदं कर्तारमेव अनुसरति खलु? अग्रिम. अहम् अभ्यासान् लिखामि. अहं कर्ता. That is उत्तमपुरुषः. न केवलं तत्र उत्तमपुरुषः न भवति. नामपदानां पुरुषः नास्ति खलु? अस्तु. एकवचनम्. अभ्यासान् कर्मपदं बहुवचने. लिखामि इस् क्रियापदं उत्तमपुरुषः. वचनम् एकवचनं. वृद्धः कथाः वदति. वृद्धः एकवचनं, कथाः स्त्रीलिङ्गे बहुवचने. सम्यक्. वदति वदधातु प्रथमपुरुषः एकवचनं. सम्यक्. कर्तानुसार. महोदय. गायकाः गीतानि गायन्ति. गायकाः बहुवचने, गीतानि आल्सो बहुवचनं. गायन्ति गी धातु बहुवचनमेव. प्रथमपुरुषः बहुवचनमेव. सम्यक्. महोदय. निर्वाहकः चीटिकाः ददाति. निर्वाहक कर्ता एकवचनं.
आम् सम्यक् चिटिकाः कर्म बहुवचनं आम् ददाति दादातु प्रथमपुरुष एकवचनं बहु सम्यक् तत्र चिटिकाः इत्युक्ते किं लेटर्स् न टिकेट् ओ निर्वाहकः कण्डक्टर् अस्ति खलु आमाम् आम् ओ कण्डक्टर्स् कण्डक्टर् टिकेट् धन्यवादाः वोकाब्युलरी रीता महोदय कृपणः नाणकानि गणयति कृपणः एकवचनं नाणकानि बहुवचने गणयति गणधातु णिच् प्रथमपुरुषः एकवचनं सम्यक् सम्यक् तत्र णिच् नास्ति तत्र स्वार्थे णिच् भवति किमर्थम् इत्युक्ते कृपणः अस्ति इस् ही मेकिंग समवन एल्स काउंट और इस् ही काउंटिंग स्वयं करोति वा अथवा तत् सः प्रेरयति वा भवान् करोतु इति कथं भवति अत्र स्वयमेव यतः कृपणः अस्ति खलु अन्यस्य कृते न ददाति कदापि न ददाति सः स्वयमेव करोति यदि स्वयमेव करोति अत्र तु दशमे गणे भवति तु स्वार्थे णिच् इति अस्ति अत्र किं भवति दशगणाः सन्ति खलु प्रतिगणे एकः तत्र प्रत्ययः भवति I forgot the name who knows who remembers the name what is the vikarana pratyayah bhavati in the 10th gana it is णिच् is the vikarana pratyaya itself but you can also have so if I say मम समीपे इदानीम् अहम् अध्यापिका अस्मि मम समीपे कानिचन पुस्तकानि सन्ति अहं न जानामि कति पुस्तकानि इति परन्तु मम पुत्रः अस्ति अहं पुत्रम् इदानीम् अहम् आह्वयामि हे पुत्र अत्र गणयतु इति तत्र णिच् प्रत्ययः स्वार्थे नास्ति तत्र अन्यत्र अहं प्रेरयामि अन्यं प्रेरयामि तत्र परन्तु अहमेव गणयामि चेत् अहं पुस्तकानि गणयामि तत्र स्वार्थे णिच् स्व अर्थे णिच् इति भवति तत्र तस्मात् वयं णिच् इति तत्र न वदामः किमर्थम् इत्युक्ते सर्वत्र सर्वेषां धातूनां विकरणप्रत्ययः तु भवति एव तो यदि णिच् तत्र वदामः तो स्पष्टं करणीयं तत्र स्वार्थे णिच् वा अथवा अस्माकं प्रेरयामि इति तस्मिन् अर्थे वा तो णिच् इति अस्ति सम्यक् एव स्वार्थे णिच् मीन्स् स्वार्थे स्व अर्थे स्वस्य णिच् निश्चित रूपेण णिच् अस्ति परन्तु प्रेरक प्रसंगः अस्ति somebody else is bound to do then what should we say there it is णिच् there it is a normal णिच् this swarte णिच् we are making that spashtam that it is actually just the vikarana pratyaya we can't use gan without the vikarana pratyaya oh yes okay so in any dhatu we will use the vikarana pratyaya so even though that yakara is coming into play it is in swarte it is that vikarana pratyaya that's being used you understood it correctly I just wanted to go into a little bit of Mohoday it's getting imprinted in the mind na? Yes, when you speak it gets imprinted when we think na still get confused yes when I speak it gets imprinted in my brain also so it's good for me also agre tu nanakani ityukte atra coins khalo coins agre धनिकः कर्मकरान् आज्ञापयति धनिकः एकवचनं कर्मकरान् बहुवचनम् आज्ञापयति एकवचनं प्रथमपुरुषः अत्र णिच् स्वार्थे णिच् नास्ति ज्ञापयति इति प्रेरयति तत्र आज्ञां ददाति तत्र प्रेरयति एताम् आज्ञां स्वीकरोतु इति कर्मकरान् प्रेरयति तत्र णिच् मध्ये अपि बहवः सन्दर्भाः सन्ति you can use dvitiya vibhakti you can use tritiya vibhakti iti tatra there are many differences so we will have an infinite class if you're okay with it and we can do natvam also at a later point slowly we can do yes take our time and just get in depth no Kanchan Mahoday knows I have like 1 million books that I want to get through so by using all your assistance I will get through them
Mahodaya, Kanchan Mahodaya, shall we start the next? We have another 9 minutes or so, 8 minutes. We can read the Visheshaha and then get into the Abhyasaha next lesson. Astu. Patatu Mahodaya. So where you from Vishesha you want to? No. To read Actually, there is a Sambhashanam, no, between Putra and Mata. okay. You be Mata and Rita Mahodaya, you be Putra. Is that okay? So putrah prathamaha. Putrah Aham putrah asmi. Vadatu. पुत्रः प्रथमः कोऽपि भिक्षुकः महोदय प्रथमः just बोधयतु कोऽपि अथवा कोऽपि what is the right that is the which विच्छेदनं पश्चात् परन्तु while pronunciation how should we do कोऽपि that forgot what it's called. Avagraha Chinna. Avagraha Chinnam is not pronounced. It is there for understanding of the readers that there is an akara over there that is being left out. So Kopi is right. Correct. Kopi bhikshukah yachite. Kim dadami? Kinchit tandulam datva tam preshayatu. Tandulam. Tandulam ityukte? Rice. Annam. But is it cooked rice or not cooked rice? It was there. It is this uncooked or not or cooked? Do we remember? Rice, I think. Tandulam means rice, no? Yes, plain rice. But without cooking. Without cooking. Okay. That's what I wanted to know. Tandulani. Grains is there, no? Grains, I think. Grains. Rice grains. Rice grains. So, Amba saha annam apekshate. Annam dadatu shriman iti vadan ma vandate. Oh, maam vandate. So Tandulam is the before cooking. So, okay, continue. We'll he wants cooked food. Annam dattam chet shlaghate api saha. Kintu idanim annam na vartate vatsa. Sambodhanam. Bubukshitaya tasmai yat rochite tat. Bhavan dan shurakarnasya bandhuhu saha annam apekshate. Dhanam prarthayate vastradanam nirikshate. Amba kimartham bhartsyate bhavati eshah tadrishah na. Darshanayna kim nyayate kechana yachana vyajena. No? Yachana vyajena. Bhiksha yachana vyajena vanchyate api. Vancyante api. What is the meaning of vanchyante? Vancyante is steal. Okay. So in the they're coming to ask for bhiksha, but they're actually stealing it. In that group. Vritha sarvasmin shankate bhavati. Vritha sarvasmin shankate bhavati. Kimartham kimapi karanameva nasti. Vritha bhavati sarvatra shankate. Sarvasmin shankate. Aham shanke bhavan sarvasmin anukampate. Asatam tavat idanim grihe annam na vartate. Bhavan ekam rupyakam dadatu annam saha अन्यगृहात् लभते एव. भवती सम्यक् एव उक्तवती अन्यगृहात् एव, परन्तु अत्र तसिल् प्रत्ययः अन्यगृहतः. ओके. But it means the same thing. समानार्थकमेव. अत्र किञ्चित् क्लेशः अस्ति खलु अवगमने. अवगमनार्थं किञ्चित् क्लेशः. तु पठामः. प्रत्येकं वाक्यं पठित्वा तत्र अवगन्तुं प्रयत्नं करिष्यामः. तत्र कोऽपि भिक्षुकः याचते इत्युक्ते किम्? कश्चित् इति तत्र चिच्चन इत्युक्ते तत्र समानरूपे तत्र अपि इति अपि
वक्तुं शक्नुमः। कश्चित् कोऽपि भिक्षुकः अस्ति, सः याचते। याचते इति तत्र याचते इत्युक्ते तत्र पृच्छति इत्युक्ते खलु, पृच्छति। किं ददामि, किं ददामि इति पुत्रः वदति। अग्रिमवाक्ये किम् अस्ति? किञ्चित् तण्डुलं दत्त्वा तं प्रेषयतु इति माता वदति। तत्र दत्त्वा इति त्वान्तमस्ति। तत्र कार्यद्वयं वदति। तत्र प्रथमं तु किमपि ददातु, तदनन्तरं प्रेषयतु, इतः प्रेषयतु इति। तण्डुलं ददातु, तदनन्तरं प्रेषयतु इति। तदनन्तरं पुत्रः वदति, अम्बा, सः अन्नम् अपेक्षते, सः अन्नम् अपेक्षते। अपेक्षते इत्युक्ते he is requiring. He is requiring. So सः अन्नम्, we usually use अपेक्ष्यते. Apekshate is usually in karmani. So tena apekshate we will usually use. Here is apekshate is actually in kartari prayoga only. He is requiring iti. Annam dadatu shriman iti vadan. Vadan iti tatra kaha pratyaya? Shatra. So while saying so, mam vandate. Saha nivedayati. Saha nivedayati. Mam nivedayati. Kim nivedayati? अन्नं ददातु श्रीमन् इति उक्त्वा मां निवेदयति। अन्नम is cooked rice. Cooked rice. Cooked something, bhojanam. Correct. It can be anything. Correct. It can be any bhojanam. That's right. अन्नं दत्तं चेत् श्लाघते अपि सः इत्युक्ते किम्? सः श्लाघते अपि। श्लाघते. He will say good things about you. He will praise. So if we give the rice, if the rice is given in karmani prayoga, annam dattam chet sah shlaghate api, he will be very happy also. Kintu idanim annam na vartate vatsa. Idanim annam na pakvam asti. It is not ready. It is not cooked. Na vartate. It is not there. Now is the next line. बुभुक्षिताय तस्मै यत् रोचते तत् इत्युक्ते किम्? तस्मै रोचते इत्युक्ते तस्मै चतुर्थी विभक्ति। वै चतुर्थी रोचते। तस्मै रोचते। So it gives pleasure to him iti tatra chaturthi vibhakti. So what is that buभुक्षिताय? He was angry. It is there. It is, if you are doing your Kovida, that is your samasta. It is a samasta padam. It is bahuvrihi samasa. This is actually because it is in chaturthi vibhakti. It is the visheshanam of tasmai. Saha asti. Saha kidrishaha asti. Saha बुभुक्षितः अस्ति. बुभुक्षितः अस्ति. बुभुक्षिताय तस्मै यत् रोचते तदेव दातव्यं खलु इति पुत्रः पृच्छति. The hungry person. कर्तृपदं किम् अस्ति? कर्तृ रोचते इत्यत्र अन्नम् एव रोचते. अन्नं, what is giving pleasure. The what is giving pleasure is the karta there. Because the rochate is a slightly strange, no, kriyapadam. Yes. Okay. Bhavan धान शूर कर्णस्य बन्धुः इत्युक्ते दानशूर कर्णः एकः अस्ति यः दानशूरः अस्ति. दानशूरः, शूरः इत्युक्ते वेलरिस् खलु. दानमपि करोति. सः कः? दाता अस्ति, महादाता अस्ति सः. शूरः अपि अस्ति. सो दानशूरकर्णस्य बन्धुः भवान् इति सा वदति. You are a relative of Karna. She's not saying it in a good way here. इदानीं सा पीडिता अस्ति. मम समीपे अन्नं नास्ति. अहं किं कर्तुं शक्नोमि? न दातुं शक्नोमि. भवान् किमर्थं मां पीडयन् अस्ति इति सा पृच्छति. भवान् दानशूरः कर्णः एव इति सा वदति. सः अन्नम् अपेक्षते. अवगन्तुं शक्नोमि. धनं प्रार्थयते. So she is extending now. भिक्षुकः आगतवान्. भवान् तु दानशूरः अस्ति. सः अन्नम् अपेक्षते, धनं प्रार्थयते, वस्त्रदानं निरीक्षते. सर्वमपि तस्य कृते सर्वमपि आवश्यकम् इति सा
She starts listing, he's a beggar, he's coming and he's begging for rice, he's begging for money, he's begging for vastram, everything. Amba, kimartham bhartsyate bhavati? Why are you nindanam kimartham karoti? Eshah tadrishah na. पुत्रः बहु किं वार्तालापं कृतवान् अस्ति भिक्षुकेन सह अधिकं वार्तालापं कृतवान् तस्मात् सः ज्ञातवान् एषः भिक्षुकः एतादृशं नास्ति इति न खलु तादृशं नास्ति he believes very easily एतादृशः नास्ति भिक्षुकः इति सः बहु दृढेन वदति दर्शनेन किं ज्ञायते केवलं दर्शनेन किं ज्ञायते भवान् तं जानाति वा न जानाति केचन भिक्षायाचन व्याजेन वञ्चयन्ते अपि इदानीं माता किं वदति माता इदानीं पाठयति भवान् इदानीं किं कृतवान् केवलं दर्शनमेव कृतवान् तं भिक्षुकस्य दर्शनमेव कृतवान् तं जानाति न खलु तस्मात् भवतः ज्ञानम् अपेक्षितं किं ज्ञानम् अपेक्षितं केचन भिक्षुकाः आगम्य वञ्चनमपि कर्तुं शक्नुवन्ति तत्र किञ्चित् अवधेयम् आवश्यकम् इति सा वदति तदनन्तरं पुत्रः वदति वृथा सर्वस्मिन् शङ्कते भवति इति भवत्याः सर्वदा शङ्का एव अम्ब इति सः वदति किमर्थं तादृशं तु माता वदति आम् अहं शङ्के भवान् सर्वस्मिन् अनुकम्पते अहं तु शङ्कां करोमि भवान् तु किं सर्वदा भवान् आम् आम् एव वदति अनुकम्पते कम्पते इति तत्र shake your head always shaking your head in all places you only say yes sarvada aam eva vadati आस्तां तावत् पर्याप्तं अस्माकं वार्तालापं पर्याप्तं we have to look up what astam is tavat I don't know what astam is you have to look asit astam asan so what do you think that will mean astam tavat means that much so astam ityukte आवयोः आवाम् आस्ताम आवाम् इति अर्थः अहं चिन्तयामि आवाम् आस्ताम् enough of what we were doing is it of the vartalapa maybe it must be some sort of prayoga normal like maryada bhasha maryada it must be something that is normal that is used maybe we say let it be ityeva tathastu ityeva tasmin arthe eva परन्तु आस्तां तावत् इति तत्र अन्यः प्रयोगः अस्ति पश्यामः अग्रे अपि आगच्छति वा इति पश्यामः इदानीं गृहे अन्नं न वर्तते पर्याप्तं तथास्तु अहं शङ्के भवान् सर्वस्मिन् अनुकम्पते तथास्तु तदा एव भवतु इदानीं तत्तु त्यजामः इदानीम् एकः एव विषयः अस्ति गृहे इदानीम् अन्नं नास्ति किं कर्तुं शक्नोमि भवान् 1 रूप्यकं ददातु इदानीन्तनकाले यदि 1 रूप्यं दास्यामः चेत् तत्र भिक्षुकः किं करोति इति न जानामि भिक्षुक 10 rupees give us back you don't have any money if it is 10 for me तस्मिन् समये 1 रूप्यकं तु अधिकम् आसीत् तो 1 रूप्यकं ददातु अन्नं सः अन्यगृहतः लभते एव सः नयति इति लभते तत्र we usually a lot of the times when we use labh dhatu we usually use it in labhyate iti a lot of the times we use karmani prayoga tena labhyate iti kimapi labhyate iti tena kimapi labhyate iti usually karmani here it is used in kartri prayoga he will get it he gets it iti tatra labhate eva he gets it from some other house anyway iti tasmin arthe अवगमनार्थं किमपि क्लेशः आसीत् वा अथवा अवगन्तुं शक्नुवन्ति खलु उत्तमम् इदानीं स्थगयामः किञ्चित् समयः अतीतः
तो I should एकनिमिषम् अहं शान्तिमन्त्रं वदामः। कञ्चन महोदय भवती वदति वा? आं महोदय। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओम्। धन्यवादाः।